माता शबरी। भारतस्य प्राचीना साध्वी माता शबरी भगवतः रामस्य अनन्या भक्ता भीलराजकुमारी सुंदरी च आसीत्। बाल्यकालात् एव सा धर्मस्य विषये चिंतनं करोति स्म। तस्याः ज्ञानस्य पिपासा आसीत्। अतैव शीघ्रमेव तस्याः चर्चा ऋषिणा मतंगेन सह अभवत्। यः ऋषिमुखः नामके पर्वतीय स्थाने वसति स्म, सा ऋषेः मतंगस्य शिष्या अभवत्। यदा ऋषिः मया प्रयाणं कृतवान् तदा सः शबरीम् उक्तवान् यत् श्रीरामः भवतीं मेलितुम् आगमिष्यति। तदा आरभ्य सा सर्वदा श्रीरामस्य एव प्रतीक्षां करोति स्म। तस्मिन् युगे बहवः योगिपुरुषाः आसन् ये भगवतः रामस्य प्रतीक्षां कुर्वन्ति स्म। ते शबरीं वदन्ति स्म यत् भवती मूर्खा अस्ति, श्रीरामः कदापि न आगमिष्यति, एतावती सज्जता व्यर्था अस्ति। किन्तु शबर्याः भक्तिः समर्पणं प्रेमं च सर्वोत्तमम् आसीत्। सा प्रतिदिनं पुष्पैः द्वारस्य सज्जतां करोति स्म। श्रीरामः यदा माता सीतायाः अन्वेषणं करोति स्म तदा सः लक्ष्मणेन सह शबर्याः समीपम् अपि आगतवान्। श्रीरामः शबर्याः बदरीफलं खादितवान्। एतानि बदरीफलानि शबरी पूर्वमेव स्वादपरीक्षणाय खादितवती आसीत्। यत् एतानि मधुराणि सन्ति न वा, सा केवलं स्वादस्य परीक्षणं कृत्वा केवलं मधुराणि बदरीफलानि एव रामाय परिवेशितवती। श्रीरामः लक्ष्मणम् उक्तवान् यत् रे लक्ष्मण, यावत् रुचिकराणि एतानि बदरीफलानि तावत् रुचिकरं भोजनम् अहं मम जीवने कदापि न कृतवान्। रामायणस्य एषः अंशः माता शबर्याः अनन्यभक्तिं प्रदर्शयति। तत्पश्चात् एव शबर्याः उद्धारम् अभवत्। श्रीरामस्य दर्शनं कृत्वा सा परलोकं प्रति गतवती। माता शबरी अस्माकं कृते उदाहरणं दर्शितवती यत् भगवान् अस्माकं प्रेमणे बुभुक्षितः भवति, व्यर्थ आडम्बरेण किमपि न भवति।